Chapter 12, the Yoga of Devotion, 20 verses. अथ द्वादशोऽध्यायः। अथ द्वादशोऽध्यायः। भक्तियोगः। भक्तियोगः। अर्जुन उवाच। अर्जुन उवाच। एवं सततयुक्ताये। एवं सततयुक्ताये। एवं सततयुक्ताये। भक्तास्त्वां पर्युपासते। भक्तास्त्वां पर्युपासते। भक्तास्त्वां पर्युपासते। ये चाप्यक्षरमव्यक्तम्। ये चाप्यक्षरमव्यक्तम्। ये चाप्यक्षरमव्यक्तम्। तेषां के योगवित्तमाः। तेषां के योगवित्तमाः। तेषां के योगवित्तमाः। श्रीभगवानुवाच। श्रीभगवानुवाच। मय्यावेश्य मनो ये माम्। मय्यावेश्य मनो ये माम्। मय्यावेश्य मनो ये माम्। नित्ययुक्ता उपासते। नित्ययुक्ता उपासते। नित्ययुक्ता उपासते। श्रद्धया परयोपेताः। श्रद्धया परयोपेताः। श्रद्धया परयोपेताः। ते मे युक्ततमा मताः। ते मे युक्ततमा मताः। ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम्। ये त्वक्षरमनिर्देश्यम्। ये त्वक्षरमनिर्देश्यम्। अव्यक्तं पर्युपासते। अव्यक्तं पर्युपासते। अव्यक्तं पर्युपासते। सर्वत्र गमचिन्त्यं च। सर्वत्र गमचिन्त्यं च। सर्वत्र गमचिन्त्यं च। कूटस्थमचलं ध्रुवम्। कूटस्थमचलं ध्रुवम्। कूटस्थमचलं ध्रुवम्। सन्नियम्येन्द्रियग्रामम्। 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 सर्वत्र समबुद्धयः। सर्वत्र समबुद्धयः। सर्वत्र समबुद्धयः। ते प्राप्नुवन्ति मामेव। ते प्राप्नुवन्ति मामेव। ते प्राप्नुवन्ति मामेव। सर्वभूतहिते रताः। सर्वभूतहिते रताः। सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम्। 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 अव्यक्तासक्तचेतसाम्। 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 अव्यक्ता हि गतिर्दुःखम्। अव्यक्ता हि गतिर्दुःखम्। अव्यक्ता हि गतिर्दुःखम्। देहवद्भिरवाप्यते। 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 ये तु सर्वाणि कर्माणि। ये तु सर्वाणि कर्माणि। ये तु सर्वाणि कर्माणि। मयि सन्न्यस्य मत्पराः। मयि सन्न्यस्य मत्पराः। मयि सन्न्यस्य मत्पराः। अनन्येनैव योगेन। अनन्येनैव योगेन। अनन्येनैव योगेन। मां ध्यायन्त उपासते। मां ध्यायन्त उपासते। मां ध्यायन्त उपासते। तेषामहं समुद्धर्ता। तेषामहं समुद्धर्ता। तेषामहं समुद्धर्ता। मृत्युसंसारसागरात्। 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 भवामि न चिरात् पार्थ। भवामि न चिरात् पार्थ। भवामि न चिरात् पार्थ। मय्यावेशितचेतसाम्। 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 मय्येव मन आधत्स्व। मय्येव मन आधत्स्व। मय्येव मन आधत्स्व। मयि बुद्धिं निवेशय। मयि बुद्धिं निवेशय। मयि बुद्धिं निवेशय। निवसिष्यसि मय्येव। निवसिष्यसि मय्येव। निवसिष्यसि मय्येव। अत ऊर्ध्वं न संशयः। अत ऊर्ध्वं न संशयः। अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुम्। अथ चित्तं समाधातुम्। अथ चित्तं समाधातुम्। न शक्नोषि मयि स्थिरम्। न शक्नोषि मयि स्थिरम्। न शक्नोषि मयि स्थिरम्। अभ्यासयोगेन ततो। अभ्यासयोगेन ततो। अभ्यासयोगेन ततो। मामिच्छाप्तुं धनञ्जय। मामिच्छाप्तुं धनञ्जय। मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि। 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 मत्कर्म परमो भव। मत्कर्म परमो भव। मत्कर्म परमो भव। मदर्थमपि कर्माणि। मदर्थमपि कर्माणि। मदर्थमपि कर्माणि। कुर्वन् सिद्धिमवाप्स्यसि। कुर्वन् सिद्धिमवाप्स्यसि। कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि। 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 कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। कर्तुं मद्योगमाश्रितः। सर्वकर्मफलत्यागम्। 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 ततः कुरु यतात्मवान्। ततः कुरु यतात्मवान्। ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात्। श्रेयो हि ज्ञानमभ्यासात्। श्रेयो हि ज्ञानमभ्यासात्। ज्ञानाध्यानं विशिष्यते। ज्ञानाध्यानं विशिष्यते। ज्ञानाध्यानं विशिष्यते। ध्यानात् कर्मफलत्यागः। ध्यानात् कर्मफलत्यागः। ध्यानात् कर्मफलत्यागः। त्यागाच्छान्तिरनन्तरम्। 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 अद्वेष्टा सर्वभूतानाम्। अद्वेष्टा सर्वभूतानाम्। अद्वेष्टा सर्वभूतानाम्। मैत्रः करुण एव च। मैत्रः करुण एव च। मैत्रः करुण एव च। निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। निर्ममो निरहङ्कारः। समदुःखसुखः क्षमी। समदुःखसुखः क्षमी। समदुःखसुखः क्षमी। सन्तुष्टः सततं योगी। सन्तुष्टः सततं योगी। सन्तुष्टः सततं योगी। यतात्मा दृढनिश्चयः। यतात्मा दृढनिश्चयः। यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिः। मय्यर्पितमनो बुद्धिः। मय्यर्पितमनो बुद्धिः। यो मद्भक्तः स मे प्रियः। यो मद्भक्तः स मे प्रियः। यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको। यस्मान्नो द्विजते लोको। यस्मान्नो द्विजते लोको। लोकान्नो द्विजते च यः। लोकान्नो द्विजते च यः। लोकान्नो द्विजते च यः। हर्षामर्षभयोद्वेगैः। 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 मुक्तो यः स च मे प्रियः। मुक्तो यः स च मे प्रियः। मुक्तो। मद्भक्तो यः स च मे प्रियः। अनपेक्षः शुचिर्दक्षः। अनपेक्षः शुचिर्दक्षः। अनपेक्षः शुचिर्दक्षः। उदासीनो गतव्यथः। उदासीनो गतव्यथः। उदासीनो गतव्यथः। सर्वारम्भ परित्यागी। सर्वारम्भ परित्यागी। सर्वारम्भ परित्यागी। यो मद्भक्तः स मे प्रियः। यो मद्भक्तः स मे प्रियः। यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि। यो न हृष्यति न द्वेष्टि। यो न हृष्यति न द्वेष्टि। न शोचति न काङ्क्षति। न शोचति न काङ्क्षति। न शोचति न काङ्क्षति। शुभाशुभपरित्यागी। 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 भक्तिमान् यः स मे प्रियः। भक्तिमान् यः स मे प्रियः। भक्तिमान् यः स मे प्रियः। समः शत्रौ च मित्रे च। समः शत्रौ च मित्रे च। समः शत्रौ च मित्रे च। तथा मानापमानयोः। तथा मानापमानयोः। तथा मानापमानयोः। शीतोष्णसुखदुःखेषु। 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 समः सङ्गविवर्जितः। समः सङ्गविवर्जितः। समः सङ्गविवर्जितः। तुल्यनिन्दास्तुतिर्मौनी। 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 सन्तुष्टो येन केनचित्। सन्तुष्टो येन केनचित्। सन्तुष्टो येन केनचित्। अनिकेतस्थिरमतिः। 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 भक्तिमान् मे प्रियो नरः। भक्तिमान् मे प्रियो नरः। भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदम्। ये तु धर्म्यामृतमिदम्। ये तु धर्म्यामृतमिदम्। यथोक्तं पर्युपासते। यथोक्तं पर्युपासते। यथोक्तं पर्युपासते। श्रद्दधानामत्परमा। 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 भक्तास्तेतीव मे प्रियाः। भक्तास्तेतीव मे प्रियाः। भक्तास्तेतीव मे प्रियाः। ॐ तत्सत्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु। इति श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। भक्तियोगो नाम। भक्तियोगो नाम। द्वादशोऽध्यायः। द्वादशोऽध्यायः।